ॐ श्री उमामहेश्वराभ्यां नमः। ॐ क्षीरं दधिघृतोपेतं मधुशर्करया युतं पञ्चामृतं प्रदास्यामि स्नानार्थं गिरिजापते। अथ पञ्चामृतस्नानं करिष्ये। ॐ श्री उमामहेश्वराभ्यां नमः। ॐ सौरभेयं महद्दिव्यं पवित्रं पुष्टिवर्धनम् स्नानायते मया दत्तं गृहेष्वसुरसत्तम। ॐ उमामहेश्वराभ्यां नमः। क्षीरस्नानं समर्पयामि। ॐ महास्वादुसमायुक्तं प्रसिद्धं परमाद्भुतम् स्नानायते मया दत्तं दधीदं गृह्यतां शिव। ॐ श्री उमामहेश्वराभ्यां नमः।